कटाक्षे रिकुलभजतां मौलिबद्धेन्दुरेखां सङ्घं चक्रं कृपाणं त्रिसुखमपि करे रुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां ॐ ऋषिरुवाच सक्रादयः सुरगणानि हदेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टभुः प्रणतिनं प्रसिरोधरां सा वाग्भिः प्रहर्ष निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षि पूज्या भक्त्या नतास्म विदधातु शुभानिसाना यस्याः प्रभावमतुलम् भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिका किल जगत् परिपालनाय नासाय चाशुभय क्षमतिं करोतु या श्रीः स्वयं सुकृतीनां भवनेष्वलक्ष्मि पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा कुलजन कुलजनप्रभवस्य ल त्वां नतः स्म परिपालय देवि विश्वम् किं वर्णयाम तवरुपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदे भगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषेर्नग्नायसे हरिहरा दिभिरप्यपार सर्वाश्रयाखिलमिदं जगदन्स भूत मौव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्त सुरता समुदीरणेन तृप्ति प्रयाति सकलेशु मखेशु देवी स्वाहा सिवे पितृगणस्य च तृप्ति हेतु रोचार्य से तो मत एव जनेश्वधा च या मुक्ति हेतु रविचिन्त्य महाव्रतात्व मभ्यस्य से सुनियतेन्द्रिय मोक्षार्षिभिर्मुनिभिरस्तसमस्त दोषेर्विद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्यजु साम्निधान मुद्गीधरम्यपदपाठवतां च साण्मां देवित्रयी भगवती भवभावनाय वार्ता च सर्वजगता परमार्तिहन्त्री मेधासि खिलशास्त्रसार दुर्गासि दुर्ग भवसा गर्नोरसङ्गा श्रीकैटभारिहृदयेककृताधिवासा गौरीत्वमेव शशि मौलिकृतप्रतिष्ठा ईत्सत्सहासमलं परिपूर्णचन्द्र बिम्बान्कारिकनकोत्तमकान्तिकान्तम् अद्यद्भुतं प्रहतमा तरुषा तथापि वत्रं विरोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं प्रकुटीकराल मुद्यच्छ साङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चैत्रं केर्जीव्यतेः कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसिको भवति कुलानि विज्ञातमेतदधुने वयदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदे सुधनानि तेषाम् तेषां यशांसि न च सीदति धर्मवर्ग धन्यास्त एव निभृतात्मजभृत्युदारा येषां सदा भवति प्रसन्ना धर्म्याणि देवि सकला निसदेव कर्माण्यद्यादृतः प्रतिदिनं सृहृती करोति स्वगम प्रयाति चतुवती प्रसाद लोकत्री फलदु दुर्ग स्मृता हरसि भीतिम से जो स्वस्थ स्मृता मतिमती वसुभान्दासी दारिद्रदुखभ्वा तनिया सर्वोपकारकरणा य एभिर्हते जगदुपेति सुखं तथे ते कुर्वन्तु नाम नरका यचिराय पापं सङ्ग्राममृत्युमधिगं म्यदिवं प्रयान्तु मत्वेतु नून महितान् विनिहंसि देवी दृष्ट्वेव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहिणोसि शस्त्रं लोकान् प्रयान्तु पिहि शस्त्रपूता इथं मतिर्भवति तेष्वपिदेति साध्वी खड्गप्रभावनिकर विस्फुरणेस्तथो गृहे शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापजानिः स्वनेन च प्राच्यां रक्ष प्रतीच्यां च च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उतरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मांस्तथा भुवं खड्गसूलगदादीनि यानि चास्त्राणि तम्बिके करपल्लवसङ्गिनि ते रस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरेर्दिव्यैः कुसुमेर्नन्दनोद्भवेः अर्चिता जगतां धात्री तथा गन्धानुलेपने भक्त्या समस्ते त्रिदशेर्दिव्यैर्धूपेस्तु धूपिता प्राहप्रसादसु मुखी समस्तान् प्रणतान् सुरान् देव्योवाचतां त्रिदशः सर्वे यदस्मत्तो विवाञ्छितं देवा ऊचुः भगवत्याकृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रु रस्माकं महिषासुरः यदि चापी भरु देयस्त्वया स्वाकं महेश्वरी संस्कृता संस्कृत त्वन्नो इनसेतह परमा पदः यश्च मक्त्य हस्तदेरे विष्टं तुं तोष्यन्त्यमलानने तस्य वितिर्धि विभवे तनादारादि संपदं वृद्धेस्मत् प्रसन्नत्वं पवेथा सर्वदा इति प्रसादिता देवेर जगतोर्थे तथात्मनः तथे त्युक्त्वा भद्रकाले बभुवांतरहिता रूपा इत्ये तत्कथितं भूपा संभूता सायथा पुरा देवी देवा सरीरे भ्यो जगत्राया हिते शिनी पुनस्च गोरी देहात्सा भूता यथा भवत पधाय दृष्ट तथा सुंभनि सुंभयो रक्षणाय च लोकानां देवानामुपकारिणी तसृणुस्व मया ज्ञातं यथावत् कथयामि ते ह्रीं ॐ